मन्महागणाधिपतये नमः श्री गुरुभ्यो नमः श्री सरस्वत्यै नमः श्री वेदपुरुषाय नमः गणनाथ सरस्वती रवि शुक्र बृहस्पति पंचैतान् संस्मरन् नित्यं वेदवाणीं प्रवर्तयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो जो नः प्रचोदयात् हरिः ओम इखे त्वर्जयत्वा वायवस्थदेवो वाहासविता प्रार्पयत् श्रेयष्ठतमाय कर्मण आप्यान् यदभामघन्या इन्द्राय भागं प्रजावति रनमीवा अयक्ष्मामावस्तेन ईशत माघशग्न सुवध्रुवा अस्मिन् गोपतौ अस्यात भवीर्जजमानस्य पशुवन् पाहि वसोः पवित्रमसिद्यौरसि पृथिव्यसि मातरिष्वनु घर्मोऽसि विश्वधासि परमेण धाम्ना दृग्स्वमाभार्माते यज्ञपतिर्भारिखीत वसोः पवित्रमसि शतधारं वसोः पवित्रमसि सहस्रधारम् देवस्त्वा सविता पुनातु वसोः पवितरेण शतधारेण सुपवाकामधुक्षः सा विश्वायुः सा विश्वकर्मा सा विश्वधायाः इन्द्रस्य त्वा भागग्न सोमेनातनचिमि विष्णो हव्यग्न रक्ष अग्नेयव्रतपतेयव्रतञ्च लिखियामि तच्छकेयान्तान्मेराध्यताम् ईदमहमनृतात् सत्यमुपैमि कस्त्वाजुनक्ति सत्वाजुनक्ति कस्मैयत्वा जुनक्ति तस्मैयत्वाजुनक्ति कर्मणे वां वेखाय वाम् प्रत्युष्टग्रक्षाः प्रत्युष्टा अरातयो निष्टप्तग्रक्षो निष्टप्ता अरातयाः उर्वान्तरिक्षमन्वेमि धूरसि धूर्वधूर्वान्तान्धूर्वतञ्जोऽस्मान्धूर्वधीतान्धूर्वजां वयं धूर्वामः देवानामसि वह्नितामग्निसस्नितामाम्बपरीतामञ्जुष्टतमान् देवहूतमाम् अर्हूतमसि हविधानस्वमाभार्माते यज्ञपतिर्भारिखीत विष्णुस्त्वाक्रमतामुरुवातायापहतज्ञरक्षो यच्छान्तां पञ्च देवस्य त्वा सवितुः प्रसवेऽश्विनोर्बाह्व्यां पूष्णो हस्ताभ्याम् अग्नये जुष्टां गृह्णाम्यग्निहोमाभ्यां जुष्टां गृह्णामि भूताय त्वा नारातयेऽस्वरभिविखिये घान्द्रिग् हन्तान् दुर्जाः पृथिव्यामुर्वान्तरिक्षमान्वे मि पृथिव्यास्त्वानाभौ सादयाम्यदित्या उपस्थे अग्ने हव्यग्रक्ष पवित्रेऽस्थो अवैष्णव्यौ सवितुर्वाः प्रसव उत्पूनाम्यच्छिदरेण पवित्रे न सुवर्जस्य रश्मिभिः देवीरापो अगरे गुवो अगरे पुवो ग्र इमामदिया जज्ञान्न यताग्रे यज्ञापति सुधातुञ्जज्ञापतिम् देव युवम् जुह्मा इन्द्रो व्रणीत वृत्रतु वर्जे जूयमिन्द्रम व्रणीध्वम् वृत्रतु वर्जे प्रोवक्षितास्थ अग्नये यत्वा जुष्टाम् प्रोवक्षाम्यग्निघोमाभ्याम् त्वा जुष्टाम् प्रोवक्षामि दैव्याय कर्मणे शुन्धवान् देव यज्जायै जदवो शुद्धाः
पराजघनुरीदाम् वस्तच्छुन्धामि शर्मास्य वधूतग्निरक्षो वधूता अरातयो दित्यास्त्वगसि प्रतितवादितिर्वेयत्तु अद्रीरसि वानस्पत्यो अग्रावासि पृथुगुह्नाः प्रतित्वादित्यास्त्वगवेयत्तु अग्नेयस्तनोरसि वाचो अविसर्जनान्देवीतयत्वा गृह्णामि बृहदग्रावासि वानस्पत्याः स इदं देवेभ्यो हविः शमि अखव सुशमि शमि अखव हविखक्रेदेहि कुक्कुटोऽसि मधुजिह्वा इखमु अर्जमावदत भयावय सङ्घातञ्जिह्मवरेखा वृद्धमसि प्रतित्वावरेखा वृद्धं वेयत्तु परापूत रक्षाः परापूता अरातयो पहतग्रक्षो वायुर्वो अविनक्तु देवो वाः सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिदरेण पाणिनाम् दृष्टिरस्य पागने अग्निमाम दञ्जहि निकक्रव्यादग्सेधादेव यजम्वः ध्रुवमसि पृथिवीयन्द्रिग्ब्रह्मवनित्वात् क्षत्रवनि सजातवन्युपदधा विभ्रातृव्यस्य वधाय अगनेय ब्रह्म गृहणीयखवधरुणामस्यान्तरिक्षान्द्रिग् ब्रह्मवनित्वा क्षत्रवनि सजातवन्युपदधामि भ्रातृव्यस्य वधाय धर्त्रमसि दिवान्द्रिग् ब्रह्मवनित्वा क्षत्रवनि सजातवन्युपदधात् विभ्रातृव्यस्य वधाय विश्वाभ्यस्त्वाशाभ्य उपदधामि जितस्थो वर्धवचितो भृगूणामङ्गिरसान्तपसातप्यदभम् शर्मास्य वधूतग्निरक्षो वधूता अरातयो दित्यास्त्वगसि प्रतित्वादितिर्वेयत्तु धिघणासि पर्वतीय प्रतित्याद् प्रतित्वाद्वित्यास्त्वगवेयत्तु दिवस्काम्भानि रसिधिघणासि पार्वतेय प्रतित्वा पर्वतीय व्ययत्तु धान्यमसि दिनु हि देवान् प्राणायत्वो दानायत्वा व्यानायत्वा दीर्घामनुप्रसीदिमायुघे धान् देवो वाः सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिदरेण पाणिना चक्षुघे त्वामहीनाम् पयोऽसि देवस्य त्वा सवितुः प्रसवेष्मेणोर्बाह्व्याम् पूष्णो हस्ताभ्याम् संवपामि समाप ओखधीभिः समोखधयोरसेन सग्रेवतीर्जगतीभिः पृच्छन्ताग्सां मधुमतिर्मधुमतिभिः पृच्छन्ताम् जनयत्ते त्वा सञ्जौमीदमगने रिदमग्निकोमयोरिखे त्वा कर्म शिविश्वायुरुप्रथा उरुप्रथसवो ऋते यज्ञपतिः प्रथतामग्निष्टेयत्वचाम् हिग्सि यद्देवस्त्वा सवितान् श्रपयतु वरेखिष्ठेधिनाके माभिर्मासाम् विक्था अतमेरुजज्ञो तमेरुजजमानस्य प्रजा भूयात्रितायत्वाद्वितायत्वैकतायत्वा देवस्य त्वा सवितुः प्रसवेष्विनोर्बाहुव्याम् पूष्णो हस्ताभ्याम् आददेयध्वरकृतान् देवेभ्य इन्द्रस्य बाहुरसि दक्षिणाः सहस्रवृष्टिः शततेजा वायुरसि तिग्मतेजाद्विखतु अवधा पृथिवी देवयजन्योखधियास्ते मूलम् माहिग्सिखाम् रजाम् गच्छ गोष्ठान वरेखतु देद्यौ वर्वधान देव सविताः
परमस्यां पृथिव्यांशतेन वा शय्यर्जोऽस्मान् वेष्टिजान्यव्वायन् द्विखमस्तमातो मामोक अपाररुम् पृथिव्यै देवयजनाद्वद्यासाम् व्रजम् गच्छ गोष्ठान वरेखतुति यद्यौवरवधान देव सवितः परमस्यां पृथिव्यांशतेन वा शय्यर्जोऽस्मान् वेष्टिजाञ्च वयान्विकमस्तमतो मामौक अररो दिवम् मा पप्तु वद्रप्सस्ते यद्याम् मास्कान् व्रजाम् गच्छ गोष्ठानाम् वरेखतु ते यद्यौवरबधा न देव सवितः परमस्यां पृथिव्यांशतेन वा शय्यर्जोऽस्मान् वेष्टिजाञ्च वयान्विकमस्तमतो मामौक गायत्रेण त्वाच्छन्दसा परिगृह्णात् मित्रैयष्टुवेन त्वाच्छन्दसा परिगृह्णात् मिजागतेन त्वाच्छन्दसा परिगृह्णामि सूक्ष्मा चासि शिवा चासि स्योना चासि सुखदा चास्युवरजस्वती चासि पयस्वती च पुराक्रूरस्य विश्रेपुवविरप्सिन्नुदाद य पृथिवीयम् जीवदानुम् जामैरयोश्चन्द्रमसि स्वधाभिस्तामुधीरासो अनुदिश्य जजन्ते प्रोक्षणीरासादयद्विखतु अवधोऽसि प्रत्युष्टग्रक्षाः प्रत्युष्टा अरातयो निष्टप्तग्रक्षो निष्टप्ता अरातयः अनिशितोऽसि सबन्नक्षितवाजिनन्त्वाजिध्यायि सम्मार्जमि प्रत्युष्टग्रक्षाः प्रत्युष्टा अरातयो निष्टप्तग्रक्षो निष्टप्ता अरातयः अनिशितासि सपत्नक्षिद्वाजिनियन्त्वाजिध्यायि सम्मार्जमि आदित्यैरास्नासि विष्णुवर्व्ययः पुवस्युवर्जयत्वा दग्धेन त्वा चक्षुघावपश्यामि अग्नेर्जिह्वासि सुहुवर्देवे अभ्यो धाम्ने धाम्ने मे भवजुखे अजुखे सवितुस्त्वा प्रसव उत्पूनाम्यच्छिदरेणापावितरे न सुवरजस्य रश्मिभिः सवितुर्वाः प्रसव उत्पूनाम्यच्छिदरे न पावित्रेण सुवरजस्य रश्मिभिः तेजोऽसि शुकरामस्य मृतमसि धाम नाम सि प्रियान् देवान् मना दृष्टान् देवयजनमसि